तु पाण्डवानीकम् युद्धं दुर्योधनस्तदा आचार्यमुपसंगम्य राजा वचनमब्रवीत् पश्यैतां पाण्डुपुत्राणाम् आचार्यमहतीं चमुं युधां द्रुपदपुत्रेण तव शिष्येण धीमताम् अत्र शूरा महेश्वासा पश्यामि विपरीतानि केशव न च श्रेयोनुपश्यामि हत्वा स्वजनमाहवे नरकांक्षे विजयं कृष्णं न च राज्यं सुखानि च किं नो राज्येन गोविन्द किं भोगैर्जीवितेन वा येषामर्थे काङ्क्षितं नो राज्यं भोगा सुखानि च परिणयमस्तिरायुद्धे प्राणाः त्यक्त्वा धनानि च आचार्यपितरपौत्राः तथैवपितामहाः मातुलः श्वशुरपौत्राः शालासम्बन्धिनस्तथा एतान् हन्तुमिच्छामि नतोऽपि मत्तोऽप्य राज्यस्य हेतो किं नु महि कृते निहत्य धार्तराष्ट्रान्नः इति स्यात् जनार्दन ताममेवाश्रये तस्मात् हत्वैतान्याततायिनः तस्मान्नार्हा वयं हन्तुं धार्तराष्ट्रान् स्वबान्धवान् स्वजनं हि कथं हत्वा सुखिनः स्याम माधव यद्यपेतेन पश्यामि योगोपहतचेतसः कुलक्षयकृतं दोषं मित्रद्रोहे च पातकं कथं न ध्येयमस्माभिः पापादस्मान् निवर्तितुं कुलक्षयकृतं दोषं प्रपश्यद्भिर्जनार्दनम् आयुधि युयुधानो विराटश्च द्रुपदश्च महारथः दृष्टकेतुश्चैकितानः काशीराजश्च वीर्यवान् पुरुजित्कुन्तिभोजश्च शैब्यश्च नरपुङ्गवः युधामन्युश्च विक्रान्तः उत्तम